ॐ नमः शिवाय। श्रीमात्रे नमः। उमामहेश्वराष्टकम्। पितामह शिरच्छेद प्रवीणकरपल्लव नमस्तुभ्यं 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 महेश्वर। निशुम्भशुम्भ प्रमुख दैत्य शिक्षण दक्षिणे नमस्तुभ्यं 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 महेश्वरी। शैलराजस्य जामातः शशिरेखावतंसक नमस्तुभ्यं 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 महेश्वर। शैलराजात्मजे मातः शातकुम्भनिभप्रभे नमस्तुभ्यं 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 महेश्वरी। भूतनादपुराराते भुजङ्गामृतभूषण नमस्तुभ्यं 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 महेश्वर। पादप्रणतभक्तानां पारिजातगुणाधिके नमस्तुभ्यं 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 महेश्वरी। हालास्येष दयामूर्ते हालाहललसद्गल नमस्तुभ्यं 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 महेश्वर। नितम्बिनी महेशस्य कदम्बवननायिके नमस्तुभ्यं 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 महेश्वरी। इति श्रीहालास्य महात्म्ये सङ्घिलकृतम् उमामहेश्वराष्टकम्। ॐ नमः शिवाय। श्रीमात्रे नमः।